अथ षष्ठः सर्गः। लङ्कायाम् तु कृतम् कर्म घोरम् दृष्ट्वा भयावहम् राक्षसेन्द्रो हनुमता शक्रेणेव महात्मना अब्रवीद्राक्षसान् सर्वान् ह्रिया किञ्चिदवाङ्मुखः धर्षिता च प्रविष्टा च लङ्का दुष्प्रसहा पुरी तेन वानरमात्रेण दृष्टा सीता च जानकी प्रासादो धर्षितश्चैत्यः प्रवरा राक्षसा हताः आविलाच पुरी लङ्का सर्वा हनुमता कृता किम् करिष्यामि भद्रम् वः किम् वो युक्तमनन्तरम् उच्यताम् नः समर्थम् यत्कृतम् च सुकृतम् भवेत् मन्त्रमूलम् च विजयम् प्रवदन्ति मनस्विनः तस्माद्वैरोचये मन्त्रम् रामम् प्रति महाबलाः त्रिविधाः पुरुषा लोके उत्तमाधममध्यमाः तेषाम् तु समवेतानाम् गुणदोषौ वदाम्यहम् मन्त्रस्त्रिभिर्हि संयुक्तः समर्थैर्मन्त्रनिर्णये मित्रैर्वापि समानार्थैर्बान्धवैरपि वाधिकैः सहितो मन्त्रयित्वा यः कर्मारम्भान् प्रवर्तयेत् दैवे च कुरुते यत्रम् तमाहुः पुरुषोत्तमम् एकोऽर्थम् विमृशेदेको धर्मे प्रकुरुते मनः एकः कार्याणि कुरुते तमाहुर्मध्यमम् नरम् गुणदोषौ न निश्चित्य त्यक्त्वा दैवव्यपाश्रयम् करिष्यामीति यः कार्यमुपेक्षेत् स नराधमः यथेमे पुरुषा नित्यमुत्तमाधममध्यमाः एवम् मन्त्रोऽपि विज्ञेय उत्तमाधममध्यमः ऐकमत्यमुपागम्य शास्त्रदृष्टेन चक्षुषा मन्त्रिणो यत्र निरतास्तमाहुर्मन्त्रमुत्तमम् बह्वीरपि मतीर्गत्वा मन्त्रिणामर्थनिर्णयः पुनर्यत्रैकताम् प्राप्तः स मन्त्रो मध्यमः स्मृतः अन्योन्यमतिमास्थाय यत्र सम्प्रतिभाष्यते न चैकमत्ये श्रेयोऽस्ति मन्त्रः सोऽधम उच्यते तस्मात् सुमन्त्रितम् साधु भवन्तो मतिसत्तमाः कार्यम् सम्प्रतिपद्यन्तमेतत् कृत्यम् मतम् मम वानराणाम् हि धीराणाम् सहस्रैः परिवारितः रामोऽभ्येति पुरीम् लङ्कामस्माकमुपरोधकः तरिष्यति च सुव्यक्तम् राघवः सागरम् सुखम् तरसा युक्तरूपेण सानुजः सबलानुगः समुद्रमुच्छोषयति वीर्येणान्यत्करोति वा तस्मिन्नेवम् विधे कार्ये विरुद्धे वानरैः सह हितम् पुरे च सैन्ये च सर्वम् सम्मन्त्र्यताम् मम इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे षष्ठः सर्गः।